श्रीमद् रामायणे युद्धकाण्डे 38 सर्गः। स तु कृत्वा सुवीलस्य मतिमारोहणं प्रति लक्ष्मणानुगतो रामः सुग्रीवमिदमब्रवीत्। विभीषणं च धर्मज्ञमनुरक्तं निशाचरं मन्त्रज्ञं च विधिज्ञं च श्लक्ष्णया परया गिरा। सुवेलं साधु शैलेन्द्रमिमं धातु शतैश्चितम् अध्यारोहमखे सर्वे वस्यामोऽत्र निशामिमाम्। लङ्कां चालोकयिष्यामो निलयं तस्य रक्षसः येन मे मरणान्ताय कृता भार्या दुरात्मना। येन धर्मो न विज्ञातो न तद्वृत्तं कुलं तथा राक्षस्या नीचया भूत्या येन तत्कर्हितं कृतम्। तस्मिन् मे वर्तते रोषः कीर्तिते राक्षसाधमे यस्यापराधान् नीचस्य वधं द्रक्ष्यामि रक्षसाम्। एको हि कुरुते पापं कालपाशवशं गतः नीचेनात्मापचारेण कुलं तेन विनश्यति। एवं सम्मन्त्रयन्नेव सक्रोधो रावणं प्रति रामः सुवेलं वासाय चित्रसानुमुपारुहतो। पृष्ठतो लक्ष्मणश्चैव मन्वगश्च समाहितः सचरं चापमुत्गम्य सुमहात्विक्रमे रतः। अन्वारुरोह सुग्रीवः सामात्यस्स विभीषणः हनुमानङ्गदो नीलो मैन्दो द्विविध एव च गजो गवाक्षो गवयः शरभो गन्धमादनः पनसः कुमुदश्चैव हरो रम्भश्च योधपः जाम्बवांश्च शुषेणश्च ऋषभश्च महामतिः दुर्मुखश्च महातेजस्तथा शतबलिः कपिः। एते चान्ये च बहवो वानरा शीघ्रगामिनः ते वायुवेगप्रवणास्तं गिरिं गिरिचारिणः। अध्यारोहं तशतशः सुवेलं यत्र राघवः ते त्वदीर्घेन कालेन गिरिमारुह्य सर्वतः ददृशुशिखरे तस्य विषक्तामिव पुरी। तां शुभां प्रवरद्वारां प्राकारपरिशोभितां लङ्कां राक्षससम्पूर्णां ददृशुर्हरियोधपाः। प्राकारजयसंस्थैश्च तथा नीलैर्निशाचरैः ददृशुस्ते हरिश्रेष्ठा प्राकारमपरं कृतम्। ते दृष्ट्वा वानराः सर्वे राक्षसान् युद्धकाङ्क्षिणः मुमुचुर्विविधान् नादांस्तत्र रामस्य पश्यतः। ततोस्तमगमत् सूर्यः सन्ध्यया प्रतिरञ्जितः पूर्णचन्द्रप्रदीप्ता च क्षपा समभिवर्तते। ततः स रामो हरिवाहिनीपतिर्विभीषणेन प्रतिसन्ध्य सत्कृतः स लक्ष्मणो योधपयोधसंवृतः सुवेलपृष्ठे न्यवसत्यदा सुखम्। इति श्रीमद् रामायणे युद्धकाण्डे 38 सर्गः।